वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। भवतां कृते अद्य परमलघुमञ्जूषायां धात्वर्थ निरूपणाख्ये पाठे मीमांसक मतखंडनं क्रियास्वरूपं च इत्यधिकृत्य अध्यापयिष्यामि। अयं 12 पाठः भवति भवताम्। अस्मिन् पाठे मंडनमिश्रमतं तत्खंडनं क्रियास्वरूपं सिद्धसाध्यत्वस्वरूपं तत्र मतभेदनिरूपणम् इत्येते अंशाः मुख्याः भवन्ति ये प्रतिपादयिष्यन्ते। इतः पूर्वस्मिन् पाठे भवद्भिः धात्वर्थ विषये प्राचीनानां दीक्षित अनुयायिनां कौण्डभट्टादीनां वैयाकरणानां मतमधीतं। तत्र च आसन् काश्चन विप्रतिपत्तयः ग्रन्थकारस्य, तदपि ज्ञातं। तत्र यद्यपि दीक्षितादयः प्राचीनाः नव्या नागेशादयः समानतया धातोः फले व्यापारे च शक्तिमङ्गीकुर्वन्ति, तथापि भेदक्व इति चेत् प्राचीनाः एकव्रन्तगत फलद्वय न्यायेन धातोः फले व्यापारे च खण्डशः शक्तिः इति वदन्ति। तेन तण्डुलं पचति इत्यादौ द्वितीयार्थस्य कर्मणः धात्वर्थफले अन्वयः उपपद्यते। अन्यथा फलस्य पदार्थेकदेशतया तत्र तदन्वय अनुपपत्ति स्पष्टैव। नव्यास्तु खण्डशः शक्तिकल्पनं गौरवं फलव्यापारयोः धातोः पृथक् शक्तौ उद्देश्य विधेय भावेन अन्वयापत्तिः तयोः स्यात् इत्यपि तत्र पूर्वस्मिन् पाठे निरूपितं। तत्कथमित्युक्ते पृथकुपस्थितयोः तथा अन्वयस्य औत्सर्गिकत्वात् एतादृशः अन्वयः उत्सर्गतया भवति। एवमेव एकपदे व्युत्पत्तिद्वयकल्पनेन कार्यकारणभावद्वयकल्पनं धातोः अर्थद्वये शक्तिकल्पनञ्च अस्ति महद्गौरवम्। तस्मात् फलावच्छिन्ने व्यापारे व्यापारावच्छिन्ने फले च धातूनां शक्तिः कर्तृकर्मार्थक तत्तत् प्रत्यय समभिव्याहारश्च तत्तद्बोधे नियामक इति वदन्ति इति एतत् सर्वं यत् पूर्वं पठितं तस्य पठितांशस्य स्मारणं कारितं। सम्प्रति मीमांसकानां मतम् अनुद्य अत्र निराक्रियते ग्रन्थकारेण। सः मुख्यः अंशः भवति। तत्रापि मीमांसकेष्वपि मण्डनमिश्रमतमत्र विशिष्य अनुद्यते। एवञ्च मीमांसकमतानुवादपूर्वकं तन्निराकरणम् एतत् सर्वम् अत्र पाठे वयं पठामः। क्रियास्वरूपं च अस्मिन्नेव पाठे निरूपयिष्यते। तत्र मीमांसकमतं कथमस्ति इति कथयामि। मीमांसकाः विशिष्य मण्डनमिश्रादयः धात्वर्थविषये इत्थम् अभिप्रयन्ति। फलं धात्वर्थः, व्यापारः प्रत्ययार्थः इति तेषाम् अभिप्रायः। तत्क्रमेण एवमस्ति। चैत्रः तण्डुलं पचति, चैत्रस्य पाकः, चैत्रो मैत्रेण पाचयति इत्यादौ धातु प्रकृतिक प्रत्ययान्ते फलव्यापारयोः भानं सर्वसम्मतम्। परन्तु उभयोः धातुवाच्यत्व स्वीकारे धातोः नानार्थकतापत्तिः। अतः धातोः फले प्रत्ययस्य च व्यापारे शक्तिः स्वीकार्या। अतएव पचति इत्यादितः फलप्रकारक भावना विशेष्यक बोधः जायते। व्यापारस्य धात्वर्थत्वे तु तदनुपपत्तिरेव। एवं प्रकृति प्रत्ययार्थयोः प्रत्ययार्थ प्रधानम् इति अभियुक्तोक्तिरपि अस्माकं मते संगच्छते इति मीमांसकाः कथयन्ति। धातुभ्यः कृतां स्वल्पसंख्याकतया बहुसंख्याक धातूनां नानार्थकता स्वीकारापेक्षया अल्पसंख्याकानां कृतामेव व्यापारवाचकत्वे लाघवं वर्तते। किंच व्यापारेण स्वाश्रयस्य आक्षेपात् कर्तुः अभिधानं कर्माख्याते
प्रधानेन फलेन स्वाश्रयाक्षेपात् कर्मणः अभिधानम् एवञ्च कर्तृकर्मणोः आख्यातपदवाच्यत्व अवाच्यत्वाभ्यां न तयोः अभिधान अनभिधान व्यवस्था किन्तु फल व्यापाराभ्यां तयोः आक्षेप अनाक्षेपाभ्याम् अतः न दोषः इति। इत्येतत् सर्वं मंडनमिश्र अनुयायिभिः किञ्च मंडनमिश्रस्य यन्मतमस्ति तदेव तैः यदुक्तं कथं तेषां मते फलं धात्वर्थः व्यापारः प्रत्ययार्थः इति संगच्छते इति तत्सर्वं तैः उपपादितं। तदस्माकं मते फलव्यापारौ धात्वर्थः इति कथयतां शाब्दिकानां मते न संगच्छते इति अधुना तेषां मतखण्डनं प्रस्तूयते। नाम मीमांसकैः फलं धात्वर्थः व्यापारः प्रत्ययार्थः इति पक्षे याः युक्तयः प्रदर्शिताः ताः क्रमेण वयं निराकुर्मः। तदित्थं व्यापारः प्रत्ययार्थः भवितुं नार्हति। प्रथमम् इदं गृह्यतां। व्यापारः प्रत्ययार्थः भवितुं नार्हति तथा सति लक्कर्मणि च भावे च कर्मकेभ्य इति पाणिन्यनुशासनस्य विरोधः स्यात्। तत्र सूत्रे कर्तरि कृत इति सूत्रात् कर्तरि इति संबध्यते। तदनुसारेण सकर्मकेभ्यः लकाराः कर्तरि कर्मणि च भवन्ति अकर्मकेभ्यस्तु भावे कर्तरि च इत्यर्थः लभ्यते। बोधकता रूपां तिबादिशक्तिं तत्तस्थानित्वेन कल्पिते लकारे प्रकल्प्य कर्तरि कर्मणि च लकाराणां विधानं क्रियते। तेन कर्तृकर्मणि एव प्रत्ययार्थत्वेन स्वीकार्ये न तु व्यापारः। नाम कर्तृर्थे कर्मार्थे एव प्रत्ययार्थः इत्येव स्वीकार्यं न तु व्यापारार्थे इति। एवञ्च व्यापारार्थ स्वीकारे सूत्र विरोधः स्पष्टः। लक्कर्मणि च भावयति सूत्रस्य विरोधः। अत्र मीमांसकाः यदि एवं वदेयुः नाम यत् सूत्रे भावप्रधान निर्देशः स्वीक्रियताम् तथा च लकाराः कर्तरि नाम कर्तृत्वे भावप्रधान निर्देशात् नाम प्रकारीभूतः धर्मः भावः इत्युच्यते। तेन लकाराः कर्तरि नाम कर्तृत्वे कर्मणि नाम कर्मत्वे विधीयन्ते। कर्तृत्वञ्च कृतिरेव कर्मत्वञ्च फलमेव तेन व्यापारस्य प्रत्ययार्थत्वं निराबाधम् इति चेत् न। पचति पक्ष्यति पक्ववान् इत्यादौ फूत्कारादि प्रतीतये नाम फूत्कारादि व्यापारः प्रत्ययार्थत्वेन स्वीक्रियते तदा सर्वत्र तत्प्रतीतये तत्र अनेक प्रत्ययानां लट् लृट् लडादीनां लङादीनां शक्तिकल्पनापेक्षया एकस्य धातोरेव शक्तिकल्पने लाघवम् इति। यदि च मीमांसकैः उच्यते युष्माभिः यत् अनेक धातूनां शक्तिकल्पनं गौरवम् इति चेत् तदपि न। त्वन्मते यदि फूत्कारादि व्यापारः आख्यात प्रत्ययार्थः तर्हि गच्छति इत्यादावपि स एव प्रत्ययः। तत्रापि समानार्थ प्रतीति वारणाय तद्बोधे पचादि समभिव्याहारस्यापि कारणत्वं वक्तव्यम्। तदित्थम् आख्यातार्थ फूत्कारत्व अवच्छिन्न विषयक शाब्दबोधं प्रति पच्धातु समभिव्याहरत तिङ्पदजन्योपस्थिति कारणम् इति अनेकविध कार्यकारण भाव कल्पनं कर्तव्यं भवति। तच्च अतीव गौरवम्। तदभावे गच्छति पतति पचति इत्यादीनामपि समानार्थ प्रतीति रूप दोषः आगच्छति। अतः लाघवात् धातोरेव शक्ति कल्पनं ज्यायः इति। एतदुपरि यदि युष्माभिः मीमांसकैः एवं कथ्यते यद् धातोः व्यापारवाचकत्वे अस्मन्मते स दोषः दुरुद्धरः अस्माभिरपि तत्तद्धातु समभिव्याहारस्य कारणं वक्तव्यम् इति तुल्यमेव गौरवम् इति चेत् न तथा चिन्तनीयम्। व्यापारः यदि प्रत्ययार्थः न तु धात्वर्थः तदा स्वार्थ व्यापार व्यधिकरण फलवाचकत्वं सकर्मकत्वं स्वार्थ व्यापार समानाधिकरण फलवाचकत्वं अकर्मकत्वम् इति व्यवस्था न स्यात्। यदि सकर्मक अकर्मक व्यवस्थायाः उच्छेदापत्तिः। यदि च युष्माभिः मीमांसकैः
प्रत्ययार्थ व्यापार व्यधिकरण फलवाचकत्वं सकर्मकत्वं तत्समानाधिकरण फलवाचकत्वं अकर्मकत्वं इति तेन व्यापारस्य प्रत्ययार्थत्वेपि त्वन्मते सकर्मकाकर्मक व्यवस्था सूपपादा इति उच्येत। भवदुक्तस्य अभिप्रायः कः इति कथयामि। आख्यात प्रत्ययार्थो यो व्यापारः तद्व्यधिकरणं यत्फलं तस्य वाच्यकः यः धातुः सः सकर्मकः। एवमेव आख्यात प्रत्ययार्थः यः व्यापारः तत्समानाधिकरणं यत्फलं तस्य वाचकः धातुः अकर्मकः इति व्यवस्था भवतां मतेऽपि संभवति इति चेत् एवमेव प्रत्ययार्थ व्यापाराश्रयत्वं कर्तृत्वं घटं भावयति इत्यादौ निजर्थ व्यापार व्यधिकरण फलाश्रयत्वेन कर्मत्वम्। अत्र कथमित्युक्ते निजर्थो यो व्यापारः तद्व्यधिकरणं यत्फलं तदाश्रयस्य प्रयोज्यकर्तुः कर्तुयप्सितम इति कर्मत्वं सिद्ध्यति इत्यादिकम् उच्येत। तर्हि एतत् पक्षे अभिधान अनभिधान व्यवस्थायाः अपि उच्छेदः स्यात्। यतः अनभिहिते इत्यधिकारे विभक्ति व्यवस्था दृश्यते। यथा चैत्रेण पच्यते तण्डुलः, चैत्रः पचति तण्डुलम् इति। अत्र आद्ये नाम चैत्रेण पच्यते तण्डुलः इति इत्यत्र तिङ्गा कर्तुः, द्वितीये कर्मणश्च अनभिधानात् तृतीया द्वितीया प्रवर्तेते इति शाब्दिकमते कर्तृकर्मणोः अभिधान अनभिधान व्यवस्था सूपपादा। आख्यातस्य व्यापारार्थकत्ववादीनां युष्माकं मीमांसकानां मते निरुक्त व्यवस्थायाः उच्छेदः स्यात्। तस्मात् व्यापारः प्रत्ययार्थः इति वक्तुं न शक्यते। न च युष्माभिः व्यापारेण आश्रयाक्षेपात् कर्तुः अभिधानं कर्माख्याते च प्रधानेन फलेन स्वाश्रयाक्षेपात् कर्मणः अभिधानम् इति वक्तव्यम्। कुतः जात्याक्षिप्त व्यक्तेरिव आश्रयस्य प्राधान्यापत्तौ क्रियाप्रधानमाख्यातम् इति यास्कवचन विरोधः स्यात्। यतः युष्माकं मते जातिः पदार्थः, जातिश्च आश्रयं विना अनुपपन्ना सती व्यक्तिमाक्षिपति। आक्षिप्तायाः व्यक्तेः यथा प्राधान्यं तत्र अवगाहते तद्वत् आख्यात प्रत्ययार्थ व्यापारेण आक्षिप्त आश्रयस्य नाम कर्तृकर्मणोः प्राधान्यात् आख्यातं क्रियाप्रधानमिति यास्कवचनस्य विरोधः भवति इत्यपि अयं दोषः भवतां मते वर्तते। अपि च पूर्वोक्तरीत्या युष्मन्मते फलस्य धातुना बोधः। यतोहि फलं धात्वर्थः इति भवद्भिः प्रतिज्ञातं मीमांसकैः। तस्मात् पूर्वोक्तरीत्या युष्मन्मते फलस्य धातुना बोधः तदाश्रयस्य कर्मणश्च आक्षेपेण बोधः तर्हि कर्मणि लकार विधानं व्यर्थमेव। तथैव व्यापारस्य आख्यातेन बोधः तदाश्रयस्य कर्तुश्च आक्षेपेणैव लाभसंभवेन लक्कर्मणि च भावे च कर्मकेभ्य इति सूत्रेण कर्तरि लकार विधानं व्यर्थं स्यात्। यतोहि कर्तुः अपि आक्षेपेणैव लाभः संजातः भवतां मते, किमर्थं तत्र लकारः विधेयः। एवमेव युष्माकं मते व्यापारस्य प्रत्ययार्थत्वे कर्तरि कर्मणि च विहितानां कृत्प्रत्ययानां कारकभावना उभयवाचकत्वे गौरवम्। तत्र कर्तृकर्मादिकारकेषु शक्तिः वक्तव्या भवति, तथैव भावनायां धात्वर्थक्रियायां च शक्तिः वक्तव्या भवति। अस्मन्मते तु शाब्दिकानां मते तु धातोः व्यापारार्थकत्वे कर्तृकर्मार्थमात्रे शक्तिर्वक्तव्या इति लाघवं वर्तते। किंच युष्माभिर्यदि कृतां कारकभावना उभयवाचकत्वरूप गौरवं परिहर्तुं तेषां कारकार्थ एव गृह्यते तदा भावविहितानां ल्युडादीनां व्यापारार्थकत्वाभावात् गमनमित्यादि व्यापाररूपमर्थं बोधयितुं न प्रभवन्ति। किन्तु तस्यार्थः संयोगमात्रं फलमात्रम् इत्यर्थः एव इत्येव अर्थः भवेत्
येन ग्रामः संयोगवान् इत्यादेरिव ग्रामः गमनवान् इत्यनिष्ट प्रयोगोऽपि स्यात् इत्यपि अयं दोषः भवतां मीमांसकानां मते। यदि तु व्यापारार्थकत्वं स्वीक्रियेत तदा व्यापारस्य वाचकत्वे तेन व्यापारेण स्वाश्रयस्य कर्तुः अभिधानं च स्यात्। तथा सति अभिधाने प्रथमा इति नियमात् चैत्रस्य गमनम् इत्यत्र कर्तुः अनभिधान प्रयुक्त षष्ठी न स्यात्, प्रथमा च स्यात् इति दोषः। एतानि दूषणानि धातोः फलमात्र वाचकत्वे संभवन्ति। अतः परं तिङः व्यापारवाचकत्वे दूषणानि उच्यन्ते। तत्र गुरुः शिष्याभ्यां पाचयति इत्यत्र हेतुमति च इति सूत्रबलात् प्रयोजक व्यापारस्य निजर्थत्वे स्थिते प्रयोज्य व्यापारः आख्यातार्थः वाच्यः। एवञ्च संख्यायाः स्ववाचक आख्यातार्थ व्यापारे अन्वयिनी एव अन्वयात् शिष्याभ्यामिति द्विवचन अनापत्तिः, पाचयति इति एकवचन अनापत्तिश्च। गुरोः अनभिधानात् तत्र प्रथमायाः अनापत्तिश्च, शिष्य शब्दात् तदापत्तिश्च इति एतावत्यः आपत्तयः आपतन्ति, एते दोषाः आपद्यन्ते। अयं भावः इतोपि स्पष्टं कथयामि। पाचयति इत्यादौ व्यापारद्वयं, पाकानुकूलो व्यापारः तदनुकूलो च यो व्यापारः निजर्थः। एवञ्च प्रयोजक व्यापारस्य निजर्थत्वात् प्रयोज्य व्यापारः आख्यात प्रत्ययस्यैव अर्थः वाच्यः। तथा सति संख्यायाः स्वं नाम संख्या तद्वाचकः यः आख्यात प्रत्ययः तस्य यः अर्थः व्यापारः तस्मिन् अन्वयिनी प्रयोज्ये एव अन्वयात् एक प्रत्ययो पात्तत्वात् संख्या व्यापारयोः एकत्रैव प्रयोज्ये अन्वयः स्यात्। तदेव स्ववाचक आख्यातार्थ व्यापारे अन्वयिनी अन्वयः वक्तव्यः इत्यत्र आगतम्। नाम स्वं नाम संख्या तद्वाचकः यः आख्यात प्रत्ययः तस्यार्थो यो व्यापारः तस्मिन् अन्वयिनी प्रयोज्ये एव अन्वयात् एक प्रत्ययो पात्तत्वात् संख्या व्यापारयोः एकत्रैव प्रयोज्ये अन्वयः स्यात्। तथा सति आख्यात प्रत्ययेन एकत्व संख्यायाः उक्तत्वात् शिष्याभ्यामिति द्विवचन अनापत्तिः। प्रयोज्य कर्तृनिष्ठ व्यापार द्वयबोधनाय एकवचनं विहाय द्विवचन आपत्तिश्च स्यात्। किंच आख्यात प्रत्ययेन व्यापारेण स्वाश्रयस्य आक्षेपात् प्रयोज्य कर्तृभिधानं प्रयोजक कर्तुः गुरोस्तु अनभिधानं, तेन तत्र अनभिधानात् प्रथमां विहाय कर्तरि तृतीया स्यात्। गुरुः शिष्याभ्यां पाचयति इति गुरुः इति प्रथमा न स्यात् इति दोषः, तदपेक्षया तृतीया स्यात्। अपि च तिङर्थ व्यापारः प्रयोज्य व्यापारः, तेन स्वाश्रयस्य आक्षेपात् शिष्ययोरेव अभिधानं, तर्हि तत्र प्रथमा स्यात्। तत्र शिष्याभ्याम् इति या तृतीया प्रयुक्ता सा न भवेत्। इत्येते अनेके दोषाः सन्ति। फलं धात्वर्थः व्यापारः प्रत्ययार्थः इति भवतां मीमांसकानां मते, तस्मात् अस्माभिः भवतां मतं नाङ्गीक्रियते। इत्येतावता अस्माभिः मीमांसकानां मतं अनूद्य खण्डितम्। अतः परं क्रियास्वरूपम् उच्यते। तत्प्रसंगात् ग्रंथकारः एवं कथयति, क्रियास्वरूपम् एवं विवृणोति। सर्वकारकान्वयितावच्छेदक धर्मवती क्रिया इति लक्षणं तत्र उक्तं। किं? सर्वकारकान्वयितावच्छेदक धर्मवती क्रिया इति। सर्वेषां कारकाणां धात्वर्थ क्रियायामेव अन्वयो भवति, तेन अन्वयिता क्रियायाम् अन्वयितावच्छेदकत्वं क्रियायां तद्धर्मवती क्रिया। एवञ्च कारकान्वयितावच्छेदक धर्मवत्वं क्रियात्वम् इति कथनेनैव इष्टसिद्धे सर्व इति विशेषणं स्फुटप्रतीतये। अधिकरणस्यापि स्वाश्रयद्वारा तत्र अन्वयः अस्ति एव इति भावः।
कारकत्वञ्च भाष्ये करोति क्रियां निर्वर्तयति इति व्युत्पत्ति प्रदर्शनात् क्रियाजनकत्वमेव न तु क्रियानिमित्तत्वम्। एवञ्च क्रियाजनकत्वात् कारकस्य जनकत्वं क्रियायाश्च जन्यत्वम् इति आयातम्। तेन जन्यजनकयोः परस्पर आकांक्षत्वेन कारकक्रिययोः परस्पर अन्वयस्यैव औचित्यम्। अत्र काचित् शङ्का भवति, नाम सर्वकारकान्वयितावच्छेदक धर्मवती क्रिया इति प्रसंगे कारकत्वञ्च भाष्ये करोति क्रियां निर्वर्तयति इति व्युत्पत्ति प्रदर्शनात् क्रियाजनकत्वम् इति यदुक्तं, तत्र काचित् शङ्का उत्थाप्यते पूर्वपक्षिणा। यथा किं करोति इति प्रश्ने पचति इति उत्तरं भवति, तद्वत् अस्ति इत्यत्र उत्तराभावाद् अस्त्यादीनां क्रियात्वं न स्यात्। इष्टञ्च तत्रापि इति चेत् अत्र वाक्यपदीयोक्तं क्रियास्वरूपमुक्त्वा शङ्का समाधानं करोति ग्रन्थकारः इत्थं, यावत् सिद्धम् असिद्धं वा साध्यत्वेनाभिधीयते आश्रितक्रमरूपत्वात् सा क्रिया इत्यभिधीयते गुणभूतैरवयवैः समूहक्रमजन्मनां बुद्ध्या प्रकल्पिता अभेदः इति बुद्ध्या प्रकल्पिता भेद क्रियेति व्यपदिश्यते इति भूवादिसूत्रस्थ प्रतिपादक हरिग्रन्थे क्रियास्वरूपं वर्णितमस्ति। कारिकयोश्च अर्थं स्वयं ग्रन्थकारः विवृणोति तत्र ग्रन्थे। क्रमजन्मनां व्यापाराणां समूहं प्रति गुणभूतैः अवयवैः युक्तः संकलनात्मिकया एकत्वबुद्ध्या प्रकल्पित अभेद रूपः समूहः क्रिया इति व्यवह्रियते इति द्वितीयायाः कारिकायाः अर्थः। गुणभूतैरवयवैः इति कारिकायाः। अत्र अवयवाश्रयं पौर्वापर्यं समुदायाश्रयम् एकत्वम्। क्षणनश्वराणां व्यापाराणां वस्तुभूत समुदायाभावात् बुद्ध्या इत्युक्तम्। बुद्ध्या प्रकल्पिता भेद इत्यत्र। पचति पक्ष्यति इत्यादावसिद्धम् अपाक्षीत् इत्यादौ सिद्धम् असिद्धं वा साध्यत्वेन अभिधीयमानं क्रिया इति वर्तते। आश्रित इति योगदर्शनं कृतम् अवयवानां क्रमेण उत्पत्त्या, अत एव आश्रित क्रमरूपा क्रिया इति आदिमकारिकार्थः। एकैक अवयवेपि समूह रूप आरोपात् अधिश्रयण कालेपि पचति इति व्यवहारः क्रियते। तादृश व्यवहारः तत्र सिद्ध्यति। अस्य सर्वस्यापि ग्रन्थस्य अयमाशयः यत् क्रिया नाम साध्यत्वेन अभिधीयमाना इति। तत्र साध्यत्वं हि न केवलम् असिद्धरूपम् अपितु सिद्धम् असिद्धं वा सर्वमपि साध्यत्वेनैव प्रतीयमानम्। तेन पचति पक्ष्यति अपाक्षीत् इत्यादौ सर्वत्रापि सिद्ध असिद्धरूपासु क्रियासु साध्यत्वरूप व्यवहारः भवति। आश्रितक्रमरूप इत्यनेन अधिश्रयणाद् अधश्रयणपर्यन्तम् अनेक व्यापाराणां पौर्वापर्यमिति सूचितम्। पचति इत्युक्ते अधिश्रयणाद् अधश्रयणपर्यन्तं भूत्काराद्यनेक मध्यवर्ती व्यापाराणां समूहः क्रिया इति व्यवहारापन्नः भवति। तेन पच धातोः नानार्थतापत्तिरपि न, सैव आश्रितक्रमरूपा क्रिया इति व्यवहारम् आप्नोति। एते च ये अधिश्रयणाद् अधश्रयणपर्यन्तं भूत्काराद्यनेक मध्यवर्ती व्यापाराः ते क्रमेण उत्पद्यन्ते। तत्र सत्स्वपि अनेकेषु व्यापारेषु बुद्धिप्रकल्पितम् अभेदमादाय एका क्रिया इति व्यवहारः संगच्छते। तदैव उक्तं वाक्यपदीये अन्यत्रापि एकदेशे समूहे वा व्यापाराणां पचादयः स्वभावतः प्रवर्तन्ते तुल्यरूपं समाश्रिताः इति। अयमर्थः व्यापाराणां क्रमिकोत्पत्तिमताम् अवान्तर व्यापाराणाम् एकदेशे नाम अवयवे समूहे समुदाये तुल्यरूपं समाश्रिताः पचादयः स्वभावतः प्रवर्तन्ते इति योजना।
एवञ्च अवयवेपि पचति इति व्यवहारः उत्पद्यते समूहवत्। अधुना क्रियायाः सिद्धसाध्यत्वे मतभेदनिरूपणं क्रियते। तत्र क्रियायाः सिद्धत्वसाध्यत्वविषयेपि ग्रन्थकारस्य अन्यैः मतभेदः वर्तते। अतः तत्र आदौ भूषणकारः किं कथयति तस्य मतानुवादः अस्माभिः अत्र प्रस्तूयते। भूषणकारमते सिद्धत्वं हि क्रियान्तर आकांक्षा उत्थापकतावच्छेदक वैजात्यवत्वे सति कारकत्वेन क्रियान्वयित्वे सति कारकान्तरान्वय योग्यत्वम्। कारकान्तर अन्वय अयोग्यत्वम् इति। क्रियान्तरं नाम अन्या क्रिया, तस्याः या आकांक्षा, अस्या अन्वयिनी का क्रिया इत्येवं रूपा आकांक्षा, तस्याः आकांक्षायाः उत्थापकतायाः अवच्छेदकं नाम परिचायकं यद्वैजात्यं नाम विजातीय धर्मः तद्वत्वे सति कारकत्वेन क्रियायाम् अन्वयित्वे च सति कारकान्तरं नाम अन्यत् कारकं तदन्वय अयोग्यत्वम्। अन्यस्य कारकस्य तत्र अन्वयः न भवति इत्यर्थः। अयं भावः यत्र अन्यस्याः क्रियायाः विषयिणी जिज्ञासायाः उत्थापकता स्यात् क्रियायाम् अन्वयः स्यात् अन्यस्य कारकस्य च अन्वय योग्यता च न स्यात् सा सिद्धपदाभिधेया। यथा पाकः इति प्रयुक्ते कृतः क्रियते करिष्यते इति वा क्रियान्तर जिज्ञासा भवति, तत्रैव अन्वयश्च भवति तस्य कारकस्य, अन्यस्य कारकस्य च तत्र आकांक्षा न भवति, तत्र क्रियाकांक्षा एव। एवमेव साध्यत्वं नाम किम् इत्युक्ते क्रियान्तराकांक्षा अनुत्थापकतावच्छेदकं सत् कारकान्तर अन्वय योग्यतावच्छेदक रूपवत्वम् इति। अस्यापि समन्वयं प्रदर्शयामि। क्रियान्तरम् अन्या क्रिया, तस्याः या आकांक्षा अस्य अन्वयिनी का क्रिया इत्येवं रूपा तस्याः आकांक्षायाः अनुत्थापकतायाः, उत्थापकतायाः भाव अनुत्थापकता, एवञ्च अनुत्थापकतायाः अवच्छेदकं परिचायकं सत् कारकान्तरम् अन्यत् कारकं तस्य यः अन्वयः तस्य अन्वयस्य या योग्यता तदवच्छेदकं यद्रूपं तद्वत्वम्। यत्र अन्यस्याः क्रियायाः आकांक्षा न भवति, केवलं कारकविषयिणी च जिज्ञासा भवति, तत् साध्यत्वम् इति। यथा पचति इत्युक्ते नात्र कस्याः अपि अपरस्याः क्रियायाः आकांक्षा उदेति, तत्र अन्वययोग्य कारकस्य तु जायते आकांक्षा। कः पचति, किं पचति, केन पचति, कस्मै पचति इत्यादि रूपेण। अत्र प्रश्नः, हिरुगाद्यव्ययानां क्रियान्तर आकांक्षा दर्शनेन साध्यत्वाभावे साध्यात्मक क्रियावाचकत्व व्यवहारः कथं भवति इति चेत् अत्र उत्तरं हिरुगाद्यव्ययानां साध्यत्वाभावेपि क्रियावाचकत्व व्यवहारस्तु क्रियामात्र विशेषणत्वात्। तत्र सिद्धत्वं पाक इत्यादौ घञादिवाच्यं, यतः तत्र घञादिना निष्पन्ने पाक इति प्रयुक्ते क्रियान्तर आकांक्षा भवति। अक्रियत, क्रियते, करिष्यते वा इत्यादि रूपेण। साध्यत्वं तु सर्वत्रैव धातु प्रतिपाद्यं तिङन्त क्रिया प्रतिपाद्यम् इत्यर्थः। तत्र क्रियान्तर आकांक्षायाः अभावात् उक्तञ्च भट्टोजिना वैयाकरणमतोन्मज्जन कारिकायां साध्यत्वेन क्रिया तत्र धातुरूप निबन्धना सिद्धभावस्तु यस्तस्याः सघञादि निबन्धनः इति कारिका। अस्याः एव व्याख्यानं तत्र कोण्डभट्टेन भूषणसारे विस्तरेण कृतम्। अत्र प्रश्नः कश्चन भवति, यदि साध्यत्वं हि क्रियान्तर आकांक्षा उत्थापकतावच्छेदक वैजात्येन उपस्थितं तद् इति चेत् तर्हि हरिं नमेत् चेत् सुखं यायात् इत्यादौ स्वभिन्न क्रियायाः यायादित्यादेः अपेक्षितत्वात् कथं तत्र साध्यत्वं भवद्भिः उच्यते इति चेत् अत्र समाधानं सुलभमस्ति। एतादृशस्थले तु चेत् शब्द समभिव्याहारेण उत्थापित आकांक्षा विद्यते, न तु कारक प्रयुक्त आकांक्षा इति। अतः नात्र साध्यत्वस्य हानिः इति सुलभः उपायः अत्र अस्ति। एतावता
सिद्धत्वं साध्यत्वं भूषणकारमते किमस्ति इति प्रतिपादितम्। अधुना नागेशमते ग्रंथकारमते साध्यत्वं नाम किम् इति साध्यत्वस्वरूपं नागेशमते यद्वर्तते तत् विवृणोमि। नागेशस्य अत्र भूषणकारादीनामपेक्षया मतं किञ्चित् भिन्नमस्ति। स हि साध्यत्वं नाम निष्पाद्यत्वमेव तत्तद्रूपेणैव बोधः इति वदति। तत्र प्रमाणञ्च प्रस्तौति। स्पष्टञ्च इदम् उपपदमतिम् इति सूत्रे भाष्ये इत्यादिना। तत्र मूले उक्तं निष्पाद्यत्वमेव तत्तद्रूपेणैव बोधः उपपदमतिम् इति सूत्रे भाष्ये स्पष्टत्वात् इत्यादिकं तत्र लिखति। तत्र निष्पाद्यत्वं नाम उत्पाद्यत्वं। पूर्वोक्तरीत्या भूषणकारादीनां मते पचति क्रियाः भवति क्रियायाः कर्तृयो भवन्ति इति महाभाष्यस्य यद्वचनं वर्तते तेन सह विरुध्येत। एवमेव भुक्त्वा गच्छति इत्यादौ पूर्वकालिकक्रियाभूतस्य भुक्त्वा इत्येतस्य साध्यत्वं न स्यात् क्रियान्तराकांक्षा उत्थापकत्वात्। तथैव पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण साधनं हि क्रियां निर्वर्तयति इति महाभाष्यवचनम् अपि साध्यत्वस्य निष्पाद्यत्वार्थमेव सूचयति। एवं साध्यत्वं नाम निष्पाद्यत्वम् उत्पाद्यत्वं। तर्हि घटं करोति इत्यादौ घटस्य उत्पाद्यत्वात् क्रियाभिन्न द्रव्यस्यापि साध्यत्वेन प्रतीतिः स्यात् इति तु नैव शङ्क्यम्। यतः तत्र करोति पदसमभिव्याहारात् तथा बोधः भवति तावदेव न तु स्वतः। यतोहि घटं करोति इति करोतिना समभिव्याहारात् एव तत्र निष्पाद्यत्वम् अस्ति इत्यादिकं सूच्यते। स्वतस्तु तत्र नास्ति। तस्मात् क्रियाभिन्न द्रव्यस्य साध्यत्वेन प्रतीतिः भवति इति एतादृश आक्षेपः नैव कर्तव्यः। अधुना एतावता अधीते पाठे भवद्भिः मीमांसकानां मतं फलं धात्वर्थः व्यापारः प्रत्ययार्थः इति ज्ञातम्। एतन्मतं विशिष्य मण्डनमिश्रादीनां तत्र तेषां मते फलं धात्वर्थः इत्यङ्गीकारात् बहुत्र दोषाः सम्भवन्ति इति तान् उद्भाव्य ग्रन्थकारेण तद्दोषपरिहारश्च वैयाकरणमते एव सम्भवति इत्यादिकं निरूपितम्। एतत् सर्वं संग्रहः भवतां कृते उच्यते अधुना। ततः प्रसंगात् क्रियास्वरूपं किमिति बोधनाय वाक्यपदीयकारोक्त क्रियालक्षणं स्वव्याख्यानपुरस्सरं प्रदर्शितं ग्रन्थकारेण। तदित्थं यावत् सिद्धम् असिद्धं वा साध्यत्वेनाभिधीयते आश्रितक्रमरूपत्वात् सा क्रिया इत्यभिधीयते। गुणभूतैरवयवैः समूहक्रमजन्मनां बुद्ध्या प्रकल्पिता भेद क्रियेति व्यपदिश्यते। तत्रैव सिद्धत्व साध्यत्व विषये कौण्डभट्टादीनां मतमादौ अनूद्य तदङ्गीकारे क्वचित् तल्लक्षण संगतिर्न स्यात् न भवति च इति भाष्यसम्मतं साध्यत्वं नाम निष्पाद्यत्वम् इति लक्षणं प्रस्तुतं। कौण्डभट्टादीनां मते सिद्धत्वं साध्यत्वं तु इत्थं विवृतं भवति। तत्र क्रियान्तराकांक्षा उत्थापकतावच्छेदक वैजात्यवत्वे सति कारकवत्वेन क्रियान्वयित्वे सति कारकान्तरान्वय अयोग्यत्वं सिद्धत्वं। क्रियान्तराकांक्षानुत्थापकतावच्छेदकं सत् कारकान्तरान्वय योग्यतावच्छेदक रूपवत्वं साध्यत्वम् इति तत्र सिद्धत्व साध्यत्वं किमिति कौण्डभट्टस्य मते नाम भूषणकारमते यदस्माभिः प्रतिपादितं तत्र उक्तं। तत्र कश्चन विरोधः आसीत् इति हेतोः निष्पाद्यत्वं साध्यत्वं नाम निष्पाद्यत्वम् इति भाष्यसम्मतरीत्या ग्रन्थकारेण अत्र प्रस्तुतम्। इत्येते विषयाः भवतां पुरतः अत्र पाठिताः। तेषां संग्रहोऽपि अधुना उक्तः। अनया रीत्या समाप्तोऽयं पाठः। शुभमस्तु।